ओम जगद्धात्री महं देवीं आदिदाथयुषुस्सुभां स्तोष्ये प्रणम्य शिरसा ब्रह्मयोनिं सरस्वतीं सदसद्देवि यत्किञ्चित् मोक्षबन्धार्थवत्पदं तत्सर्वं त्वय्यसंयोगं योगवद्देवि संस्थितं त्वमक्षरं परं देवि यत्र सर्वं प्रतिष्ठितं अक्षरं परमं ब्रह्म जगच्चैतत्क्षरात्मकं दारुण्यवस्थितो वहिः भौमाश्च परमाणवः तथा त्वयि स्थितं ब्रह्म जगच्छेदमशेषतः ओंकाराक्षर संस्थानं यत्ते देवि स्थिरास्थिरं तत्र मात्रात्रयं सर्वं अस्ति यद्देविनास्ति च त्रयो लोकाः त्रयो देवाः त्रैविध्यं पावकत्रयं त्रीणि ज्योतींषि वर्गाश्च त्रयो धर्मादयस्तथा त्रयो गुणाः त्रयः शब्दाः त्रयो दोषाः तथा श्रमाः त्रयः कालाः तथावस्थाः पितरः अहर्निशादयः एतन्मात्रात्रयं देवि तव रूपं सरस्वति विभिन्नदर्शिनामाद्या ब्रह्मणो हि सनातना सोमसंस्था हविस्संस्था पाकसंस्थाश्च सप्त याः तास्तदुच्चारणाद्देवि क्रियन्ते ब्रह्मवादिभिः अनिर्देश्यं तथा चान्यदर्थमात्राश्रितं परम् अविकार्यक्षयं दिव्यं परिणाम विवर्जितं तवैव च परं रूपं यन्न शक्यं मयेरितुं न चास्येन नवाजह्वा ताल्वोष्ठादिभिरुच्यते इन्द्रोऽपि वसवो ब्रह्मा चन्द्रार्कौ ज्योतिरेव च विश्वासं च विश्वरूपं विश्वेशं परमेश्वरं सांख्यवेदान्तवेदोक्तं बहुशाखास्थिरीकृतं अनादिमध्यनिधनं सदसन्नः सदेवतु एकं त्वनेकमप्येकं भवभेदसमाश्रितं अनाख्यं षड्गुणाख्यं च षट्काख्यं त्रिगुणाश्रियं नानाशक्तिमतामेकं शक्तिवैभाविकं परं सुखासुखमहत्सौख्यं रूपं तव विभाव्यते एवं देवि त्वया व्याप्तं सकलं निष्कलं जगत् अद्वैतावस्थितं ब्रह्मा यच्चद्वैते व्यवस्थितं येऽर्था नित्या ये विनश्यन्ति चान्ये ये वा स्थूला ये च सूक्ष्माच्च सूक्ष्माः ये वा भौमौ येऽन्तरिक्षेऽन्यतो वा तेषां सत्यं त्वत्त एवोपलब्धिः यच्चामूर्तं यत्यमूर्तं समस्तं यद्वा भूतेष्वेकमेकं च किञ्चित् यद्दिव्यस्तिक्ष्मातले खेञ्जतो वा तत्सम्बन्धं त्वत्स्वरैः व्यञ्जनैश्च।